द्वितीयस्कन्धः अतेकोनविंशोऽध्यायः 19th chapter from sloka 16. तेनेतमाह तक्षत्तः भगवान् आदिसूकरः नाकम्पत मना क्वापि प्रजाहत इव द्विपः प्रजाहत इव द्विपः मना क्वापि प्रजाहत इव द्विपः अतो रुधा सृजन्मायाम् योगमायेश्वरे हरौ यां विलोक्य प्रजास्त्रस्ताः मेनिरेस्योपसंयमम् प्रववुर्वायवच्चण्डाः चण्डाः तमः पांसवमैरयम् दिग्भ्यो निपेतुर्ग्रावाणः क्षेपणैः प्रहिता इव द्यौर्नष्टभगना भ्रौघैः सविद्युत्स्तनयित्नुभिः वर्षद्भिः पूयकेशासृक् विन्मूत्रास्थीनि चासकृत् गिरयः प्रत्यदृश्यन्त नानायुधमुचो नघ दिग्वाससो यातु धान्यः दिग्वाससो यातु धान्यः
शूलिन्यो मुक्तमूर्धजाः बहुभिर्यक्षरक्षोभिः पत्यश्वरथकुञ्जरैः आततायिभिरुत्सृष्टा हिंस्रावाचोति वैशसाः प्रादुष्कृतानामायानाम् आसुरीणा विनाशयत् आसुरीना सुदर्शनास्त्रं भगवान् सुदर्शनास्त्रं भगवान् प्रायुङ्क्तदयितं त्रिपात् प्रायुङ्क्तदयितं त्रिपाद प्रादुष्कृतानामायानाम् आसुरीना विनाशयते सुदर्शनास्त्रं भगवान् प्रायुङ्क्तदयितं त्रिपाद तदादिते समभवत् सहसा हृदि वेपथुः स्मरन्त्या भक्तुरादेशम् तनाचास्विप्रशुश्रुवे विनष्टासु स्वमायासु स्वमायासु भूयश्चाव्रज्य केशवम् रूषोपगूहमानो मुम् रूषोपगूहमानो ददृशेव स्थितं बहिः ददृशेव स्थितं बहिः विनष्टासु स्वमायासु भूयश्चावृज्य केशवो रूषोपगूहमानो मुम् ददृशेव स्थितं बहिः तं मुष्टिभिर्विनिघ्नन्तम् वज्रसारैरधोक्षजः करेण कर्णमूले हन्
यथा त्वाष्ट्रं मरुत्पतिः स आहतो विश्वजिता हि अवज्ञया स आगतो विश्वजितादि अवत्यया स आगतो विश्वजितादि अवत्यया परिभ्रमद्गात्र उदस्तलोचनः परिभ्रमद्गात्र उदस्तलोचनः परिभ्रमद्गात्र उदस्तलोचनः विशीर्णबाह्वङ्घ्रिशिरोरुहोपतत् विशीर्ण भाग्वन् गिरि गिशिरोरुगोपददे विशीर्ण भाग्वन् भाग्वन् विशीर्णबाह्वङ्घ्रिशिरोरुहोपतत् गिरीष्ण भाग्वन् गिशिरोरुगोपददे यथा नगेन्द्रो लुलितो नभस्वता यथा नगेन्द्रो लुलितो नभस्वता यथा नगेन्द्रो लुलितो नभस्वता स आगतो जितात्मवज्ञया परिभ्रमद्गात्र उदस्तलोचनः विशीर्णभाग्वन् ऋषिरोरुहोपददे विशीर्णबाह्वङ्घ्रि विशिष्टभाग्वङ्घ्रि शिरोरुहोपददे विशिष्टभाग्वङ्घ्रि शिरोरुहोपददे यथा नगेन्द्रो लुलितो नभस्वता शितौषयानं तमकुण्ठवर्चसम् करालदंश्रं परिदष्टगच्छदम् अजादयो वीक्ष्य शशंसुरागता अहो इमां को नु लभेत संस्थितिम् यं योगिनो योगसमाधिनारहो यं योगिनो योगसमाधिनारहो यं योगिनो योगसमाधिनारहो ध्यायन्ति लिङ्गादसतो मुमुक्षया ध्यायन्ति लिङ्गादसतो मुमुक्षया ध्यायन्ति लिङ्गादसतो मुमुक्षया तस्यैष दैत्यऋषभः पदाहतो तस्यैष दैत्यऋषभपदाहतो तस्यैष दैत्यऋषभपदायतो मुखं प्रपश्यन्तनुमुत्ससर्जः मुखं प्रपश्यं तनुमुत्ससर्जः मुखं प्रपश्यं तनुमुत्ससर्जः ध्यायन्ति लिङ्गादसतो मुमुक्षया तस्यैव यं योगिनो योगसमाधिनारहो यं योगिनो योगसमाधिनारहो ध्यायन्ति लिङ्गादसतो मुमुक्षया तस्यैष दैत्यऋषभः सदा अतो मुखं प्रपश्यं तनुमुत्ससर्जः एतौ तौ पार्षदावस्य शापाध्यातावसत्कतिम् पुनः कतिपये स्थानम्
प्रपद्येते ह जन्मभिः देवा ऊचुः देवाऊचुः नमो नमस्ते अखिल यज्ञतन्तवे नमोऽयमस्ते किल यज्ञतन्तवे नमो नमस्ते किल यज्ञतन्तवे स्थितौ गृहीतामलसत्त्वमूर्तये स्थिलो गृहीतामलमत् स्थितौ गृहीताम् अलसत्त्वमूर्तये गृहीतामलसत्त्वमूर्तये स्थितौ गृहीतामलसत्त्वमूर्तये स्थितौ गृहीतामलसत्त्वमूर्तये दिष्ट्या हतोऽयं जगताम् अरुन्तुदस्त्वत्पादपत्या वयमीश निर्वृताः दृष्ट्या हतोऽयं जगतामरुन्धुतस्वत्यादभक्त्या वयमीश निर्वृताः दृष्ट्या अयोऽयं हतोऽयम् अयोऽयं दिष्ट्या हतोऽयं जगतामरुन्तुदस्त्वत्पादभक्त्या दृष्ट्या हतोऽयं जगतामरुस्तुतस्वत्पादभक्त्या वयमीश निर्वृताः दृष्ट्या दृष्ट्या हतोऽयं जगतामरुन्तुतस्वत्पादभक्त्या वयमीश निर्वृताः देवावूचुः नमो नमस्ते किल यज्ञतन्तवे स्थितौ गृहीतामलसत्त्वमूर्तये दृष्ट्या अतोऽयं जगतामरुत्तुतस्त्वत्पादभक्त्या वयमीश निर्वृताः मैत्रेय उवाच एवं हिरण्याक्षमसह्य विक्रमम् प्रसादयित्वा हरिरादिसूकरः जगामलोकं स्वमखण्डितोत्सवम् समेलितः पुष्करविष्टरादिभिः मैत्रेय उवाच मया यथानुक्तमवादिते हरेः मया यथानुक्तमवादिते हरेः मया यथानुक्तमवादिते हरेः कृतावतारस्य सुमित्रचेष्टितम् कृतावतारस्य सुमित्रचेष्टितौ यथा हिरण्याक्ष उदारविक्रमः यथा हिरण्याक्ष उदारविक्रमः महावृदे क्रीडनवन्निराकृतः महाकृते क्रीडनवन्निराकृतः महामृदे क्रीडनवन्निराकृतः यथानुक्त मया यथानुक्तमवादिते हरेः कृतावतारस्य सुमित्रचेष्टितौ यथा हिरण्याक्ष उदारविक्रमः
महामृदे क्रीडनवन्निराकृतः सूत उवाच इति कौशारवाख्याता आश्रुत्य भगवत्कथा शक्तानन्दं परं लेभे महाभागवतो द्विज अन्येषां पुण्यश्लोकानाम् अन्येषां उद्धाम यशसां सताम् उद्धाम यशसां सदाम् उपश्रुत्य भवेन्मोदः उपसृत्य भवेन्मोदः श्रीवत्साङ्कस्य किं पुनः श्रीवत्साङ्गस्य किं पुनः अन्येषां पुण्यश्लोकानाम् उद्धाम यशसां सदा उपसृत्य भवेन्मोदः श्रीवत्साङ्गस्य किं पुनः योगजेन्द्रं जशग्रस्तम् ध्यायन्तं चरणाम्बुजम् क्रोशन्तीनां करेणूनाम् विश्वतो मोचयद्रुतम् तं सुकाराद्यं ऋजुभिः तं सुकारात्य मृदुभिः अनन्यशरणैर्नृभिः अनन्यशरणैर्नृभिः कृतज्ञः को न सेवेत कृतज्ञः को न सेवेत दुराराध्यमसाधुभिः दुरारात्यमसाधुभिः तं सुकारात्य मृदुभिः अनन्यशरणैर्नृभिः कृतज्ञः को न सेवेत दुरारात्यमसाधुभिः यो वै हिरण्याक्षवधं महाद्भुतम् विक्रीडितं कारणसूकरात्मनः शृणोति गायति अनुमोदते जसा विमुच्यते ब्रह्मवधादपि द्विजाः
एतन्महापुण्यमलं पवित्रम् एतन्महापुण्यमलं पवित्रम् एतन्महापुण्यमलं पवित्रम् धन्यं यशस्यं पदमायुराशिषाम् धन्यं यशस्यं पदमायुराशिषाम् धन्यं यशस्यं पदमायुराशिषाम् प्राणेन्द्रियाणां युधि शौर्यवर्धनम् प्राणेन्द्रियाणां युधि शौर्यवर्धनम् प्राणेन्द्रियाणां युधि शौर्यवर्धनम् नारायणोऽन्ते गतिरङ्गशृण्वताम् नारायणोऽन्ते गदिरङ्गशृण्वताम् नारायणोऽन्ते गदिरङ्गशृण्वताम् एतन्महापुण्यमलं पवित्रम् धन्यं यशस्यं पदमायुराशिषाम् प्राणेन्द्रियाणां युधि शौर्यवर्धनम् नारायणोऽन्ते गदिरङ्गशृण्वताम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संविधायां तृतीयस्कन्धे हिरण्याक्षवधो नैकोनविंशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रेमिकेन्द्र सद्गुरु महाराज की जय।